अथ ऋणमुक्तिगणेशस्तोत्रम्। ओम अस्य श्री ऋणविमोचन महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्ठुप् ऋणविमोचन महागणपतित्यर्थे जपे विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्ते एकाक्षरं त्वेकदन्तमेकं ब्रह्मा सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्ते एकाक्षरं त्वेकदन्तमेकं ब्रह्मा सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्ते एकाक्षरं त्वेकदन्तमेकं ब्रह्मा सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्ते
एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्ते। एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्ते। एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्ते। एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते।
पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋषच्छेदो न संशयः। सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्ते। एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्ते। एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्ते। एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्ते। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्ते। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्ते। सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्ते। एतद् ऋणहरं स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत्।
ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राक्षं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्वं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये एतद् स्तोत्रं त्रिसन्ध्यं या पठे नरः षड्मासाभ्यन्तरे तस्य ऋषच्छेदो न संशयः सहस्रदशं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्तिगणेशस्तोत्रं सम्पूर्णम्।